मे देवाला या सोम्रवस्त्रामृता या वीणा या ब्रह्माच्युतशङ्करः प्रभृतभिः देवैः सदा वन्दिता सा मां पातु सरस्वती भगवती निःशेषजाड्यापहा। लां ब्रह्मविचारसार परममाद्यां जगद्व्यापिनीम् अवीणापुस्तकधारिणीमभयदां हस्ते स्फाटिकमालिकां च दधतीं पद्मासने संस्थिताम् वन्दे तां परमेश्वरीं भगवतीं बुद्धिप्रदां विद्यावन्तं यशशवन्तं लक्ष्मीवन्तं जनं कुरु रूपं देहि जयं देहि यशो देहि द्विषो जहि। यत्र योगेश्वरः कृष्णो यत्र पार्थो धनुर्धरः तत्र श्रीरविजयो भूतिर्ध्रुवा नीतिर्मतिर्मम। ॐ हिरण्यवर्णां हरणीं शुभ रजतस्रजां चन्द्रां हिरण् तां मा आवह जातवेदो लक्ष्मीमनपगामनीं यस्यां हिरण्यं वेन्दे अश्वपूर्वां रथं मध्यां हस्तिनादप्रमो गणीं श्रियं देवीमुपहवये श्रीरमां देवीरजुषतां काङ्क्षोष्मितां हिरण्यप्राकार मार्द्रां ज्वलन्तीं तृप्तां मे स्थितां पद्मवर्णां तामिहोप श्रियं चन्द्रां प्रभाषां यशसा ज्वलन्तीं श्रियं तां पद्मनीमिं शरणं प्रपद्ये मे नश्यतां त्वां वृणे आदित्यवर्णे तपसो द्विजातो वनस्पतिस्तव तस्य फलानि तपसा नुदन्तो या अन्तरायाश्च बाह्या अलक्ष्मी उपैतु मां देवसखा कीर्तिश्च मणिना सह प्रादुर्भूतोऽस्मि राष्ट्र श्यामलां ज्येष्ठामलक्ष्मीं नाशयाम्यहम् अभूतिमसमृद्धिं च सर्वां निरनुद मे गृहात् गन्धद्वारां दुरादर्शां नित्यपुष्टां करीषणीम् ईश्वरीं तामिहोपवये श्रियं मनसः काममाकु वाचः सत्यमसीमहि पशूना रूपमान्नस्य मयि श्री श्रयतां यशः कर्दमेन प्रजा भूता मयि सम्भव श्रियं वाशय मे कुले मातरं। पद्ममालिनीम् आपः सृजतु स्निग्धानि चेक्कलि तव शमे गृहे नीच श्रियं वाशय मे कुले आर्द्रां पुष्करणि पुष्टिं पिङ्गलां पद्ममालिनीं हिरण्मयीं लक्ष्मीं जातवेदो म आवह आर्द्रां यः करणीं यष्टिं सुवर्णां हेम सूर्यां हिरण्मयीं लक्ष्मीं जातवेदो मावह तां मा आवह जातवेदो लक्ष्मीमनपगामनीं यस्य हिरण्यं प्रभूतं गावो दास्योऽश्वान् विन्देऽहं पुरुषानहं यः शुचिः प्रयतो तो भूत्वा जुह्यादाज्यमन्वहं सूक्तं पञ्चदशार्थं च श्रीकामः सततं जपेत्। ॐ सहस्रशीर्षा पुरुषः सहस्राक्षः सहस्रपात् स भूमिग्वं सर्वतः स्पृष्ट्वा ततिष्ठदशाङ्गुलं पुरुष एव त्वं सर्वं यद्भूतं यच्च भावयम् उतामृत त्वशेषानो यदन्येन तावानस्य महिमातो जयांश्च पुरुषः पादोऽस्य विश्वाभूतानि त्रिपाद मृतं दिवि त्रिपाद ऊर्ध्वा उदयत् पुरुषः पादो शेहा भवत् पुनः ततो विश्वं गव्यक्रामत् शासन नशने अभिततो विराट जायत विराजो अधिपुरुषः पश्चाद्भूमिर्मथो पुरः तस्मात् यज्ञात् सर्वहुतः ऋतं पृषदाज्ययं पशुंस्तां चक्रे वायव्या नाराण्यग्राम्य च ये तस्मात् यज्ञात् सर्वहुतः। छन्दाग्वंसि जगिरे तस्मात् यजुः तस्मात् जायत तस्माद्दश्वा अजायन्त ये के चोभयादत गावो हजगिरे तस्मात् तस्माज्जा अजावयः तां यज्ञं वर्हसि प्रोक्षणपुरुष जातमग्नता तेन देवा अयजन्त शाद् यत पुरुषं व्यतधोकतिधा व्यकल्पयन्मुखं किमस्यासीत् किं बाहो किमुरो पादा उच्येते ब्राह्मणो मुखमासीर्बाहो राजन्य यादवैश्यः पद्भ्यां शूद्रो अजायत चन्द्रमा मनसो जातश्चक्षो सूर्यो अजायत श्रोत्रा वायोश्च प्राणाश्च मुखात् नाभ्या आसीदन्तरिक्षग्वं श्रेष्णो। क्षमवर्तत पद्भ्यां भूमि दृशः श्रोत्रार्तथा लोकान् अकल्पयं यत पुरुषेण हविषा देव यज्ञमतन्वत वशन्तो श्यासीदाज्यं ग्रीष्म रद्ववि सप्तस्या क्षणपरिधयस्त्रिसप्तः समिध कृता देवा यदज्ञं तन्वाना पुरुषं पशुं यज्ञेन यज्ञमयजन्तो देवास्तानि धर्माणि प्रथमा ते हनाकं महिमानो शचन्त यत्र पूर्वे साध्याः सन्ति देवाः। ॐ अब्राह्मण ब्राह्मणो ब्रह्मवर्चसी जायताम् आराष्ट्रे राजन्यः। जायतां दोग्ध्रीधेनुर्वोळ नडवानाशो शक्तिः पुरन्धि ओषा जिष्णु रथेष्ठा सभे यो युवास्य यजमानस्य वीरो जायताम् अमेनिकामेन पर्जन्यो वर्षतु फलवत्यो नो दयः पच्यन्तां योगक्षेमो न कल्पतां मन्त्रार्था सिद्धयः सन्तो पूर्णाः सन्तो मनोरथाः शत्रूणां बुद्धिनाशोऽस्तु मित्राणामुदयस्तव। ॐ पूर्णमदः पूर्णमिदं पूर्णात् पूर्णमादाय पूर्णमेवावशिष्यते। ॐ शान्तिः शान्तिः।